श्री श्रीगणपति अष्टोत्तरशतनामावली ॐ गजाननाय नमः ॐ गणद्वक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्वैवमातुराय नमः ॐ द्विमुखाय नमः दीपाय नमः ॐ सुखनिधये नमः ॐ सुराद्वक्षाय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजटराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलस्वराय नमः ॐ प्रमदाय नमः ॐ प्रथमाय नमः ॐ प्राज्ञाय नमः ॐ विघ्नकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ गिरातये नमः ॐ श्रीपतये नमः ॐ वाग्पतये नमः ॐ शृङ्गारिणे नमः ॐ अश्रितवस्थलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ बलाय नमः ॐ बलोदिताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ पूष्णे नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृते नमः ॐ चामीकरप्रभाय नमः ॐ पुष्करोतिष्पतवारिणे नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्ते नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ सर्वसि नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः शोभ्याय नमः ॐ कुञ्जारुसरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ कपिदवनप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणी नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जितमन्मदाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ जासी नमः यक्षकिन्नरसेविताय नमः ॐ गङ्गसुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनादाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिष्ये नमः ॐ भक्तनिधिये नमः भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अपाकृतपराक्रमाय नमः ॐ सत्यधर्मिणे नमः ॐ सुखये नमः ॐ सरसाम्बुनिधयै नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्कणिमेखलाय नमः ॐ समस्तदेवतामूर्तय नमः ॐ सहिष्णवे नमः ॐ विघातकारिणे नमः ॐ सततोदिताय नमः ॐ विश्वगद्रस्यै नमः विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मतवेषाय नमः ॐ अपराजिते नमः ॐ समस्तजगदाय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ अक्रान्तचिदचित्रभवे नमः ॐ श्रीविघ्नेश्वराय नमः